जय जय श्री सीताराम, जय बजरंगबली महाराज। प्रिय भक्तों, आप सभी का हमारे YouTube channel पर स्वागत है। प्रिय भक्तों, इस महामंत्र को सुनकर एक दिन में हजारों लोग लाभ ले रहे हैं। आप भी एक बार सुने फिर देखें चमत्कार। 15 सेकंड में ही होगा असर। अगर आपके जीवन में परेशानी बहुत बड़ी है तो आप प्रभु श्री हनुमान जी महाराज का ध्यान करके इस मंत्र को नित्य 108 बार बोले व सच्चे मन से सुने। आप मंत्र पूरा सुन भी नहीं पाओगे, जीवन में चमत्कार होना शुरू हो जाएगा। आपको प्रभु श्री हनुमान जी महाराज की कृपा की अनुभूति होगी और जीवन की बड़ी से बड़ी परेशानी कोई भी हो 2 घंटे के अंदर खत्म हो जाएगी। बड़े से बड़ा संकट व अंधकार मिट जाएगा। प्रिय भक्तों, यदि आप किसी भी मंत्र को सच्चे मन से सुनते हो तो सुने, यदि नहीं सुनते हो तो इस महामंत्र को पूरा सुने, फिर देखें कि किस तरह से मंत्र का असर व प्रभाव होता है। अगर आप प्रभु श्री हनुमान जी महाराज पर भरोसा करके किसी भी मंत्र का जाप करेंगे तो निश्चय ही आपके जीवन में चमत्कार होगा। प्रिय भक्तों, आपको बता दें, यह महामंत्र जब भी सुने तो कम से कम 11 बार या 21 बार या 108 बार पूरा सुने, फिर देखें चमत्कार। प्रिय भक्तों, आइए बिना देर किए हुए इस महाशक्तिशाली मंत्र को जानें। प्रिय भक्तों, अगर आप हमारे चैनल पर नए होइएगा, चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बजरंगबली लिखकर अपनी हाजिरी अवश्य लगा दीजिएगा। आइए बिना देर किए हुए इस महाशक्तिशाली मंत्र को सुने। मंत्र है ओम नमो हनुमते भयभंजनाय सुखम कुरु फट स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखम ओम नमो हनुमते भयभंजनाय सुखम कुरु फट स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखं फट् स्वाहा। ओम नमो हनुमते भयभंजनाय सुखं कुरु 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 फट् स्वाहा। ओम नमो हनुमते भयभंजनाय सुखं ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखं ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय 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 सुखं ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय सुखं ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय सुखं ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय सुखं ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय सुखं ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। ओम नमो हनुमते भयभंजनाय सुखं। ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखं। ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। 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 ओम नमो हनुमते भयभंजनाय सुखं। ओम नमो हनुमते भयभंजनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय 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 ॐ नमो हनुमते भयभञ्जनाय सुखं कुरु फट् स्वाहा। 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 ॐ नमो हनुमते भयभञ्जनाय सुखं।